ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तत्पुरुषसमासप्रकरणं पठन्तः स्मः। समासेषु तत्पुरुषसमासप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य चतुर्थः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। गतपाठे तत्र स्तोकान्तिकदूरार्थकृच्छ्राणिक्तेन इति सूत्रमादौ अस्माभिः पठितम्। स्तोकादयः तान्तेन समस्यन्ते इति तस्य अर्थः दृष्टः। तत्पुरुषश्च समासो भवति। तत्र स्तोकान्मुक्तः, अल्पान्मुक्तः, अन्तिकादागतः, अभ्यासादागतः, दूरादागतः, विप्रकृष्टादागतः, कृच्छ्रादागतः इति इमानि उदाहरणानि दृष्टानि। इमानि सर्वाणि अपि समस्तपदान्येव सन्ति। अत्र पूर्वपदस्य सुपः लोपः ङसि इति प्रत्ययस्य लोपः न भवति इति भावः। अलुक् भवति केन? पञ्चम्या स्तोकादिभ्यः इत्यनेन। ततः षष्ठी इति समासविधायकं सूत्रं पठितं। राज्ञः पुरुषः, राजपुरुषः इति उदाहरणं तत्र साधितं। याजकादिभ्यश्च इति सूत्रान्तरं षष्ठीसमासविधायकं पठितं। येभिः षष्ठ्यन्तं समस्यते इति तस्य अर्थः दृष्टः। ब्राह्मण, याजकः, देवपूजकः इति उदाहरणद्वयं तत्र अस्माभिः साधितं। षष्ठी इति सूत्रेण एव सिद्धे कुतः याजकादिभ्यश्च इति चेत् तत्र त्रिजगाभ्यां कर्तरि इति निषेधः अत्र न प्रवर्तेत। त्रिजगाभ्यां कर्तरि इत्यस्य निमित्तानि सन्ति, परन्तु तन्न प्रवर्तेत। एतदर्थं याजकादिभ्यश्च इति सूत्रं भवति इति पठितं। ततः गुणात्तरेण तरलोपश्चेति वक्तव्यम् इति वार्तिकं पठितं। तत्र गुणवाचकात् नाम तत्र पठितं तरबन्तं यद्गुणवाची तेन सह समासः तरलोपश्च इति वार्तिकस्य अस्य अर्थः दृष्टः। ततः न निर्धारणे इति सूत्रस्य किञ्च पूर्णगुणसुहितार्थसद्वेदवेति सूत्रेण विहितस्य च निषेधस्य प्रतिप्रसवः अयं भवति इति उक्तम्। सर्वेषां श्वेततरः सर्वश्वेततरः इति उदाहरणं साधितं। सर्वेषां महत्तरः सर्वमहान् इति च उदाहरणान्तरं साधितं। ततः षष्ठीसमासविधायकं वार्तिकान्तरम् एकं पठितं। कृद्योगा च षष्ठी समस्यते इति वाच्यम् इति। तत्र प्रतिपदविधाना षष्ठी न समस्यते इत्यस्य निषेधः कर्तृकर्मणोः कृत् इत्यनेन विहितायाः षष्ठ्याः सन्दर्भेन प्रवर्तेत समासे। तदर्थम् इदं वार्तिकमुक्तम्। इद्मस्य प्रव्रश्चनः, इद्मः प्रव्रश्चनः इति उदाहरणं तत्र साधितं। ततः षष्ठीनिषेधविषये अस्माभिः पठितं सूत्रं तत्र प्रथमं पठितं। न निर्धारणे इति। निर्धारणे या षष्ठी
सा न समस्यते। यतश्च निर्धारणमित्यनेन निर्धारणषष्ठी च अस्माभिः पूर्वं पठिता। नृणां द्विजः श्रेष्ठः। अत्र नृद्विजः इति समासः न भवति, परन्तु नृणां द्विजः इति वाक्यमेव भवति। ततः प्रतिपदविधानषष्ठी न समस्यते इति वाच्यमिति वार्तिकमस्माभिः पठितं, यच्च कारकेषु स्मृतमासीत्। सर्पिषः ज्ञानम् इति तत्र उदाहरणं साधितं। ततः पूर्णगुणसुहितार्थसदव्ययतव्यसमानाधिकरणेन इति सूत्रं पठितुम् आरब्धम् अस्माभिः। प्रकृतसूत्रे किं किम् अनुवर्तते, प्रकृते सूत्रे कति पदानि सन्ति, कथं विग्रहः, कश्च समासः इत्यादिकम् अस्माभिः गते पाठे विस्तरेण पठितम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। सर्पिषो ज्ञानमिति अत्र ज्ञो विदर्थस्य करणे इति विहितषष्ठ्याः समासो न भवति, न निर्धारणे इति प्रत्याख्येयम् एव इति भाष्ये स्पष्टमित्यलम्। पूर्णगुणसुहितानि अर्था येषां ते पूर्णगुणसुहितार्थाः ते च सच्च अव्ययं च तव्यश्च समानाधिकरणं चेति समाहारतुं वा तृतीया इति तत्र एतावत्पर्यन्तश्च व्याख्यायाः भागः पठितः। अयम् अस्माकं क्रमे चतुर्थः पाठः प्रवृत्तः अभूत्। अधुना तावत् तत्पुरुषसमासप्रकरणस्यास्य अस्माकं क्रमे पञ्चमः पाठः आरब्धो भवति। तत्र व्याख्याम् अनुसरामः। कथयति अग्रे व्याख्याता, तदाह पूर्णाद्यर्थैरिति। मूले सूत्रार्थः द्रष्टव्यः। पूर्णाद्यर्थैः सदादिभिश्च षष्ठी न समस्यते। एवं खलु, नाम पूर्वपदं तु अस्ति षष्ठ्यन्तम्, उत्तरपदं तत्र पूर्णप्रत्ययान्ततां भजते वा, गुणवाचकः वा अस्ति, अथवा सुहितादिषु कश्चन वर्तते वा। तर्हि षष्ठी इत्यनेन सूत्रेण विहितः यः समासः सः नात्र प्रवर्तते। एवं खलु, इति कश्चन विशेषः अत्र वर्तते सूत्रार्थे। ततः अग्रे अधुना उदाहरणानि पश्यामः। तत्र व्याख्याता कथयति, पूर्ण इति मूले उक्तं खलु, पूरणे। कोऽपि प्रायः कथयति उदाहरणं वक्ष्यते इति शेषः। पूर्णे अथवा पूर्णार्थे अथवा पूर्ण इत्यनेन किं विवक्षितमिति अचिरेण ज्ञास्यते। उदाहरणं वक्ष्यते नाम अचिरेण अत्रैव अग्रे उदाहरणं कथयन्नस्मि इति भावः। सतां षष्ठ इति। सतां षष्ठः कथयति, षण्णां पूर्ण इत्यर्थे। तस्य पूर्णे डट् षट् कतिकतिपयचतुरां थुक् इति षष्ठ इति शब्दस्य रूपसिद्धिविषये सूत्राणि कथयन्नस्ति। शश इति मूलप्रातिपदिकं भवति।
तेन प्रातिपदिकेन सह तस्मात् प्रातिपदिकात् डट् प्रत्ययः विधीयते, तस्य थुगागमः भवति, ष्टुत्वं भवति, टकारस्य ठकारः भवति, षष्ठ अषष्ठ। तदिदं सविस्तरं तद्धितप्रकरणे अग्रे अस्माभिः पठिष्यते। समीचीनं। ततः अग्रे कथयति। आं तर्हि प्रकृते पश्यन्तु। पूर्णप्रत्ययान्तः षष्ठ इति शब्दः वर्तते, अतः सताम् इत्यनेन सह समासो न भवति, अन्यथा तत्र किमपि सत् षष्ठः इति समस्तं पदम् अनिष्टं भवति स्म। एवं खलु। ततः सतां षष्ठः इति वाक्यावस्था एव भवति। सम्यक् व्याख्याता कथयति। न च कुम्भपूरणम् इत्यत्रापि सः निषेधः स्यादिति वाच्यं काच्यमिति जातमस्ति। भवन्तस्तत्र परिष्कुर्वन्तु, का स्थाने वा इति कुर्वन्तु। यदि भवतां पुस्तके अपि सोऽयं क्लेशः अस्ति तर्हि सम्यक् वा इति स्यात्। एवं खलु। पुनः पश्यन्तु। न च कुम्भपूरणम् इत्यत्रापि सः निषेधः स्यादिति वाच्यं सोजिलोपे चेतपादपूरणम् इति निर्देशेन पूरणार्थकप्रत्ययस्यैव ग्रहणात्। कश्चन कथयेत्, नाम पूर्वपक्षः अस्ति, अस्यां पङ्क्तौ अपि पूर्वपक्षः अस्ति। कः? भोः, सूत्रे विद्यमानेन पूरण इति शब्देन कथं भवता पूर्णप्रत्ययार्थावगमः कृतः? पूर्ण इति शब्दस्य स्वं रूपं गृह्यताम्। प उ ऋ आ ण आ एतावतां वर्णानां समूहः पूर्ण इति शब्दः गृह्यताम्। अतः प्रकृते तथा चेत् तथा चेत् कुम्भपूरणं, कुम्भस्य पूरणं, कुम्भपूरणम् इत्यत्र समासः न स्यात्। कुम्भस्य पूरणं, पूरणं नाम पूर्तिः, कुम्भस्य पूरणम् इत्येव प्रयोगः स्यात्। एवं खलु। परन्तु तथा नास्ति। अत्र पूर्ण इति शब्दः न, पूर्ण इति पूर्णार्थे अष्टाध्याय्याम् उक्तः प्रत्ययः यः तदन्तशब्दः अत्र ग्राह्यः। एवं खलु। तर्हि कथमिदमुच्यते इति चेत् सूत्रकारस्य पादपूरणम् इति प्रयोगः तत्र प्रमाणं भवति। सोजिलोपे चेत् पादपूरणं। सूत्रमिदं पूर्वं पठितमस्माभिः। पादस्य पूरणं पादपूरणम्। एवं खलु। तत्र यदि पूर्णशब्द एव अत्र सूत्रे गृहीतः स्यात् तर्हि पादपूर्णम् इति समासप्रयोगः सूत्रकारेण नैव क्रियेत। सोजिलोपे चेत् पादस्य पूर्णम् इति उच्येत। अतः सूत्रकारस्य व्यवहारः अत्र ज्ञापकः भवति यत् प्रकृते पूर्णप्रत्ययः पूर्णशब्दद्वारा ग्राह्यः, न तु पूर्णशब्दः इति भावः। समीचीनम्। अग्रे कथयति उञ्छषष्ठाङ्कितसैकतानि इत्यत्र तु उञ्छात्मकषष्ठः इति व्याख्येयम्। क्वचित् काव्ये वा अथवा क्वचित् प्रयोगः अस्ति। उञ्छषष्ठाङ्कितसैकतानि। तर्हि तत्र उञ्छस्य षष्ठः इति किमपि विग्रहस्य युक्तिः वर्तते। तथा चेत् समासः कथम्?
उञ्छस्य षष्ठस्य अङ्कितसैकतानि अथवा अङ्कितानि सैकतानि इति किमपि वा वक्तव्यं, यतोहि समासः इदं न युज्यते इति चेत् तत्र उच्यते उञ्छात्मकषष्ठः एवं रीत्या तत्र विग्रहः कर्तव्यः। उत्तरबदलोपि समासः तत्र वर्तते, तत्र षष्ठीसमासः नास्ति इति कृत्वा तन्निषेधप्रवृत्तिरपि अत्र न भवति पूर्णगुण इत्यादिना। षष्ठ इति पूर्णप्रत्ययान्ततां भजते खलु, अतः कारणात् अयं प्रयोगः अपि युज्यते। अतः उत्तरबदलोपव्यवस्था अपि काचित् विशिष्टा व्यवस्था वर्तते। अग्रे अस्माभिः सा विस्तरेण पठिष्यते। यद्यपि पूर्वम् असकृत् मुखनासिका वचननासिका इत्यादिषु वा मुखसहिता नासिका मुखनासिका इति उत्तरबदलोपि समासः तत्र उच्यते। एवञ्च अन्यत्रापि इतरत्रापि अस्माभिः षष्ठीसमासविषये एवं नाम तत्र अवधानं कर्तव्यं यत् तत्र पूर्णप्रत्ययान्तः यदि शब्दः वर्तते तस्यैव षष्ठ्यन्तस्य समासस्य निषेधः वक्तव्यः इति कश्चन एकः विषयः। पूर्ण इति शब्दसम्बद्धः विषयः, अथवा पूर्ण इति शब्दसम्बद्धः अत्र विषयः सम्पन्नतां गतः। अग्रे तावत् गुण इति शब्दः वर्तते सूत्रे। व्याख्याता कथयति गुण इति मूले गुणे इति कथयति उदाहरणं वक्ष्यते इत्यर्थः। नाम गुणे उदाहरणं वक्ष्यते। कथयति प्रधानत्वेन वा उपसर्जनत्वेन वा गुणवाची गुणशब्दः व्याख्यानात्। प्रधानत्वं वा भवतु उपसर्जनत्वेन वा भवतु, प्रधानत्वेन वा भवतु उपसर्जनत्वेन वा भवतु, गुणवाची गुणशब्दः तत्र प्रकृते स्वीक्रियते व्याख्यानात्। तदाह काकस्य कार्ष्ण्यम् इति, ब्राह्मणस्य शुक्ला इति। काकस्य कार्ष्ण्यं कथं गुणवाचकत्वं भवति तद् अग्रे कथयति। कृष्णशब्दात् गुणवचनब्राह्मणादिभ्यः कर्मणि षञ् इति अग्रे पठिष्यते इति भावे षञ्। अतः कृष्णस्य भावः कार्ष्ण्यम् इति गुणवाचकशब्दः वर्तते, एषः कार्ष्ण्यशब्दः। अतः एतेन सह काकस्य इति षष्ठ्यन्तस्य समासः प्राप्तः षष्ठी इत्यनेन, परन्तु पूर्णगुण इत्यादिना सूत्रेण निषिध्यते। अतः तत्र काककार्ष्ण्यम् इति न भवति। सम्यक्। अपरमपि उदाहरणं दत्तं खलु मूले, ब्राह्मणस्य शुक्लाः। व्याख्याता कथयति शुक्लशब्दात् तु गुणवचनेभ्यो मतुपो लुक् इति लुक्। तत्र गुणवचनेभ्यः यः मतुप् भवति तस्य लुक् भवति, न शुक्लम् अस्याः वर्तते अथवा येषां वर्तते ते शुक्लाः इति मतुप् प्रत्ययः भवति, तस्य लुक् भवति। तदिदमपि अग्रे विस्तरेण पठिष्यते। सम्यक्। अतः प्रकृते षष्ठीसमासः प्राप्तः अत्रापि ब्राह्मणस्य शुक्लाः इति, परन्तु प्रकृतसूत्रे गुणशब्दग्रहणसामर्थ्यात् सः समासो न भवति इति स्पष्टता जायते। सम्यक्। इदानीम् अग्रे कश्चन विशेषः उच्यमानः वर्तते। मूले अपि व्याख्याता तत्सम्बद्धाम् अवतरणिकामादौ कथयन् अस्ति। कथयति ननु दन्ताः इति शेषपूरणेन ब्राह्मणस्य दन्ताः शुक्लाः इत्यर्थे ब्राह्मणशब्दस्य दन्तशब्देन एव अन्वयात्
शुक्लशब्देन अन्वयाभावात् असामर्थ्यात् कथमिह समासप्रवृत्तिः खलु मानव तत्र कः प्रयोगः दन्ताः नाम दन्ताः इति शेषपूर्णेन ब्राह्मणस्य दन्ताः तत्र शेषपूर्णेन दन्ताः इत्युच्यते खलु दन्ताः कस्य दन्ताः इति जिज्ञासायां शेषपूर्णेन ब्राह्मणस्य दन्ताः अथवा अन्यस्य कस्यचित् वा दन्ताः शुक्लाः नाम तत्र मूले उदाहरणं दत्तं खलु ब्राह्मणस्य शुक्लाः परन्तु के दन्ताः शुक्लाः शुक्लम् येषाम् अस्ति इति शुक्लाः के ते दन्ताः अतः तत्र वस्तुतः दन्ताः इति अध्याहार्यं दन्ताः इति न चेत् अन्यत् किमपि वा ब्राह्मणस्य पटाः शुक्लाः इति वा वक्तव्यम् एवं खलु तत्र कथयति ननु दन्ताः इति शेषपूर्णेन ब्राह्मणस्य दन्ताः शुक्लाः इत्यर्थे ब्राह्मणशब्दस्य दन्तशब्देन एव अन्वयात् ब्राह्मणशब्दस्य दन्तशब्देन अन्वयः नाम सम्बन्धो भवति शुक्लशब्देन अन्वयाभावात् शुक्लशब्देन अन्वयस्तु न भवति असामर्थ्यात् एवं खलु कथमिह समासप्रवृत्तिः तर्हि समासप्रवृत्तिरेव नास्ति तर्हि निषेधेनापि किम् एवं खलु यतोहि सामर्थ्यं नास्ति कथं समासप्रवृत्तिरित्यतः यदा प्रकरणादिनेति तत्र मूले अवलोक्यतां यदा प्रकरणादिना दन्ताः इति विशेष्यं ज्ञातम् एवं खलु तदा इदम् उदाहरणं प्रकरणादिना दन्ताः इति विशेष्यं ज्ञातं तदा इदम् उदाहरणं सम्भवति व्याख्याता कथयति प्रकरणात् अर्थाद् वा इत्यर्थः दन्ताः संयुक्ताः शुभावाः न तु विरलाः न तु विरलाः इत्यादि दन्तवर्णेन प्रकृते यदा ब्राह्मणस्य शुक्लाः उच्यते तदा प्रकरणात् दन्ताः इति विशेष्योपस्थितिः प्रकरणानां सन्दर्भानुसारं प्रसङ्गानुसारं यदा वा सर्ववर्णेषु दन्तवस्त्रभूषणेषु प्रकृतेषु ब्राह्मणस्य शुक्लाः इत्युच्यते तदा अर्थात् दन्ताः इति विशेष्योपस्थितिः तदा सामर्थ्यसत्त्वात् समासे प्राप्ते निषेधः इत्यर्थः एवं खलु इति समासस्य प्रकरणादिना अत्र नैव सामर्थ्यस्य प्रकरणादिना अत्र निर्वाहः कर्तुं शक्यते इति काचित् युक्तिः प्रदर्शिता वर्तते सम्यक् अतः समासोऽपि प्राप्तः भवति नैव षष्ठीसमासः अपि प्राप्तः भवति ततः एतेन निषेधः क्रियते केन पूर्णगुणसहितात् इत्यादिना सम्यक् अग्रे कथयति अत्र आकडारादेका संज्ञा इति सूत्रोक्तगुणवचनसंज्ञकानां तृतीया तत्कृतार्थेन गुणवचनेन इति सूत्रे प्रपञ्चितानां गुणानां न ग्रहणम् अत्र गुणवचनशब्दाभावात् किन्तु भूतो गुणवचनात् इति सूत्रे भाष्ये प्रपञ्चितानां सत्त्वे निविशिते अपैति इत्यादि लक्षणलक्षितगुणानामेव ग्रहणमिति बोध्यम् एतेन आकडारादेका संज्ञा इति सूत्रभाष्ये तद्धितान्तस्य गुणवचनत्वपर्युदासात् कथङ्कार्षण्यादिशब्दानां गुणवाचित्वम् इति निरस्तम् सम्यक् इति उद्ग्रन्थस्थाः केचन विचाराः अत्र सन्त्युक्ताः अस्माभिः यथामति अवगन्तुं यत्नः कर्तुं शक्यते पुनः पुनः पठित्वा वा स्पष्टीकरणं प्राप्तुं शक्यते अथवा चिन्तनाधीनं सर्वमपि शास्त्रजातम् एवं खलु इदानीम् अग्रे पुनः कश्चन विशिष्टः विचारः क्रियमाणः वर्तते तत्रोच्यते अथ अर्थगौरवमित्यादौ
षष्ठीसमासं साधयितुमाह। अनित्योऽयमिति अर्थस्य गौरवम् अर्थगौरवं कथं समासः कृष्णस्य कार्षणम् इति प्रकृते अपि अर्थस्य गौरवम् इति तदेव गुणवाचकशब्दः खलु। अतः प्रकृतेपि समासः कुतः इति सूचयितुमाह। समासः अत्र शक्यः साधयितुं, परन्तु तत्र युक्तिः काचित् दर्श्यमाना वर्तते। का सा इति चेत् कथयति अनित्योऽयमिति संज्ञाप्रमाणत्वादिति मूले द्रष्टव्यम्। एवं खलु अनित्योऽयं गुणेन निषेधः तदा शिष्यं संज्ञाप्रमाणत्वात् इति निर्देशात्। कथम् इदं निर्देशभूतं भवति इति चेत् उच्यते संज्ञायाः प्रमाणत्वं संज्ञाप्रमाणत्वं तस्मात् इति विग्रहः अत्र प्रमाणत्वस्य गुणत्वात् तेन षष्ठीसमासनिषेधात् समासनिर्देशः अनुपपन्नः स्यात्। एवं खलु इति अस्ति विशेषः। अतः गुणेन समासनिषेधः अनित्यः इति विज्ञायते इति इत्यर्थः। यदि नित्य एव भवति स्म तर्हि तत्र नाम संज्ञायाः प्रमाणत्वं संज्ञाप्रमाणत्वम् इत्यत्र समस्तप्रयोगं न करोति स्म। नाम संज्ञाप्रमाणत्वम् इति समस्तपदत्वेन न व्यवहरति स्म पाणिनिः, तथापि व्यवहृतं सूत्रकारेण। अतः तस्य व्यवहारेण ज्ञायते यत् तत्र अयं समासनिषेधः अनित्यः वर्तते। नाम प्रयोगं दृष्ट्वा क्वचित् प्रवर्तते, क्वचिन्न च प्रवर्तते इति भावः। सम्यक् अग्रे कथयति इत्यादीति मूलयुक्तं खलु। आदिना गुणकार्स्यमित्यादिसङ्ग्रहः इति इत्यादि इति नाम संज्ञाप्रमाणत्वात् इत्यादि निर्देशात् इत्युक्तं खलु। गुणकार्स्यम् इत्यपि पाणिनिना एव क्वचित् प्रयोगः कृतः अस्ति खलु। अतः तस्यापि सङ्ग्रहः अत्र भवति। अग्रे कथयति वस्तुतस्तु अनित्यः गुणेन निषेधः एवं खलु इति अयमर्थः भाष्ये न दृश्यते। गुणेन निषेधः अनित्यः इति यथा सूत्रकारेण प्रतिपाद्यमानं वर्तते ततः भाष्ये नास्ति। न च कृष्णैकत्वमित्यादि समासानुपपत्तिर्वाच्यम् एवं खलु। नाम समासः एव तत्र न स्यात् इत्यपि न वक्तव्यं। कुतः पङ्क्तिविंशतिरिंशति सूत्रे विंशत्यादिशब्दाः भाववचनाः भवन्ति इत्युक्त्वा गवां विंशतिर्गवां सहस्रम् इत्यर्थे गोविंशतिर्गोसहस्रम् इत्यादि प्रयोगात् इति काचित् युक्तिः दर्शिता। अग्रे कथयति अर्थगौरवम् इत्यादौ तु अर्थगतं गौरवं मध्यपदलोपि समाधो बोध्यः इति शब्देन्दुशेखरे प्रपञ्चितम्। शब्देन्दुशेखरः इत्याख्यः यः ग्रन्थः तस्मिन् ग्रन्थे इदं प्रपञ्चितम् अस्ति सविस्तारं तत्रापि वयं द्रष्टुं शक्नुमः इति। समीचीनं। तर्हि पूरणगुण एवं पूरणगुण इति तत्र द्विविधयोः पदयोः विषये अत्र एतावता उक्तम्। अग्रे कथयति व्याख्याता सुहितपदं व्याचष्टे इति सुहितार्थस्तृप्त्या इति नाम सुहितपदस्य अर्थः उच्यमानः वर्तते। एवं खलु तत्र
किं सुहितार्थास्त्रिप्यर्थाः इति मूले उक्तं खलु सुहितार्थास्त्रिप्यर्थाः इति कथयति नपुंसके भावे क्त इति भावः एवं खलु तत्र नाम एषु पदेषु वस्तुतः अत्र सुहितार्थसन्तृप्त्या तत्र सुहितार्थास्त्रिप्त्यर्थाः इति यदुक्तं खलु नाम सुहितार्थः अर्थात् तृप्त्यर्थः इति भावे भवति तर्हि सुहितार्थः तृप्त्यर्थः इत्यत्र सुहितशब्दे तत्प्रत्ययः कुतः तद् उच्यमानमस्ति अत्र किं नपुंसके भावे क्तः इति भावः सम्यक् किम् अग्रे कथयति उदाहरणम् इति पश्यामः फलानां सुहित इति अग्रे उच्यते नाम उदाहरणविषये उच्यते मूले उक्तम् अस्ति खलु कथयति करणत्वस्य अविवक्षायां सम्बन्धविवक्षायां षष्ठी अयञ्च नियमः पूर्वं पठितः अस्ति खलु किं कर्मादीनामपि सम्बन्धविवक्षायां षष्ठ्येव इति अग्रे उच्यते अर्थग्रहणात् फलानां तृप्तिः इत्यादावपि न समासः क्व सुहितार्थ इत्यत्र अर्थग्रहणं कृतं खलु एवं खलु वस्तुतः फलानां सुहितः तत्र तृप्त्यर्थाः सुहितार्थाः इत्युक्तं खलु अतः तृप्त्यर्थेषु सुहितः इति शब्दः अपि अन्तर्भवति इति भावः एवं खलु अतः फलानां सुहिता नाम फलानां तृप्तिः इति भावः आम् तर्हि यतोहि नपुंसके भावे क्तः इति भावे क्तप्रत्ययः एवं खलु फलानां सुहित इत्यत्र परन्तु भावे चेत् तर्हि आम् सम्यक् भावेव क्तप्रत्ययः अतः प्रकृते सुहितशब्दः वर्तते किञ्च सुहितार्थः शब्दः यदि भवति फलानां तृप्तिः इति अर्थग्रहणात् तदर्थापन्नः अन्योऽपि शब्दः स्वीकर्तुं शक्यः अतः फलसुहित नाम फलानां तृप्तिः इत्यत्रापि समासः न भवति इति विषयः स्पष्टः कृतः अग्रे कथयति फलसुहितम् इति कथं समासः इत्यतः आह तृतीया समासस्तु स्यादेवेति करणत्वविवक्षायां तृतीया एवं खलु फलैः सुहितं फलसुहितं फलैः तृप्तिः इति भावः कथयति कर्तृकरणे कृता बहुलम् इति समासः इति भावः तृतीया समासस्तु भवत्येव तत्र क्लेशः नास्ति तथा चेत् फलसुहितमिति सिद्ध्यति परन्तु फलानां सुहित इति तु न सिद्ध्यति कथयति तर्हि सुहितयोगे षष्ठीसमासनिषेधः व्यर्थः तर्हि किं षष्ठीसमासेन वा न यतोहि तृतीयासमासस्तु भवत्येव खलु इत्यतः स्वरे विशेषः तथा नास्ति स्वरे विशेषः अस्ति कथयति तृतीयासमासे तृतीयाकर्मणि इति पूर्वपदप्रकृतिस्वरः षष्ठीसमासे तु समासस्य इति अन्तोदात्तत्वमिति फलभेद इति भावः तृतीयासमासे तत्र पूर्वपदप्रकृतिस्वरः अपेक्षितः तच्च अग्रे पठिष्यते तृतीयाकर्मणि इत्यादिना सूत्रेण षष्ठीसमासे तु अन्तोदात्तत्वं स्यात् तन्नापेक्षितम् अतः षष्ठीसमास एव न भवतु तृतीयासमासस्तु भवतु षष्ठीसमासः न भवतु इति कृत्वैव सुहितार्थ तत्र सुहितार्थैः षष्ठीसमासस्य षष्ठ्यन्तस्य समासस्य निषेधः
उच्यते इति भावः। एवं खलु। ततः अग्रिमः कः विषयः अस्ति पश्यन्तु। तत्र पूर्णगुणसुहितार्थः सत् सदव्ययतव्य इत्युक्तं खलु। सत् इति अस्ति अग्रिमः विषयः। तत्र मूले कथयति खलु सत् इति व्याख्याता तत्र कथयति सदिति कथयति सद्योगे षष्ठी समासनिषेधः उदाह्रियते इत्यर्थः। एवं खलु। तर्हि किमिदं सत् शब्दः वा अथवा कस्यचित् संज्ञाविशेषो वा इति चेत् व्याख्याता तत् स्पष्टीकुर्वन् अस्ति। तौ सत् इति शतृशानचोः सदिति संज्ञा वक्ष्यते। शतृप्रत्ययस्य शानचप्रत्ययस्य च सत् इति संज्ञा भवति इति तौ सत् इति सूत्रेण अग्रे वक्ष्यते। सम्यक्। तर्हि तत्र उदाह्रियते। मूले पश्यन्तु द्विजस्य कुर्वन् द्विजस्य कुर्वाणः खलु। द्विजस्य कुर्वन् इति शतृप्रत्ययान्तत्वं भजते। नाम सत् संज्ञा अस्ति शतृप्रत्ययस्य। सत् इत्यनेन प्रत्ययः गृह्यते, अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति न्यायस्य उपस्थितिरपि अत्र अवगन्तव्या। सम्यक्। कथयति ननु द्विजस्य कुर्वन् इति न कर्मणि षष्ठी। कर्मणि षष्ठी न कुतः नलोकाव्ये निष्ठा खलर्थतृणाम् इति निषेधात्। नापि द्विजस्य घटं कुर्वन् इति घटाद्यपेक्षया शेषषष्ठी। तर्हि सापेक्षत्वेन असामर्थ्यात् कुर्वन् इत्यनेन समासा प्रवृत्तेः इत्यतः किङ्कर् इत्यर्थः। नाम सामर्थ्यमस्ति अत्र अन्वयं दर्शयितुं। तत्र किङ्कर् इत्येतस्य अध्याहारः क्रियते। द्विजं परिचरन् इत्यर्थः। द्विजं कुर्वन् द्विजस्य कुर्वन् इत्यस्य कोऽर्थः द्विजं परिचरन् इत्यर्थः। क्रियधातुः इह परिचरणे वर्तते इति फलितं। परिचरणं नाम सेवा अथवा तस्य सेवकत्वं भृत्यत्वं वा तत्र विवक्षितं भवति। एवं खलु। अतः प्रकृतिसामर्थ्यमस्त्येव इति उच्यते। द्विजस्य कुर्वाणः इत्यत्रापि एवमेव विचारः। कृधातुः उभयपदी भवति। परस्मैपदित्वे सति शत्रुप्रत्ययः अपि सम्भवति। आत्मनेपदित्वे सति शानच् प्रत्ययोऽपि भवति इति अत्र अवगन्तव्यम्। सम्यक्। ततः अग्रे उच्यते अव्ययम् इति। पूर्णगुणसुहितार्थसद् अथवा सत् इत्येतावतः विषयस्य तु स्पष्टता जाता। इदानीम् अव्ययम् इत्येतस्य विषये उच्यते। उदाहरणं वक्ष्यते इति शेषः। एवं खलु। तत्र ब्राह्मणस्य कृत्वा इत्यस्ति। कृत्वा इति अव्ययं वर्तते। क्त्वा प्रत्ययान्तानाम् अव्ययत्वं भवति इति अव्ययप्रकरणे अस्माभिः पठितं। विस्तरेण तु क्त्वा प्रत्ययविधानम् अग्रे कृदन्तेषु पठिष्यते। कृतप्रत्ययः अयं भवति क्त्वा इति। कृदव्ययम् इदं भवति।
ब्राह्मणस्य कृत्वा तत्र ब्राह्मणस्य इति षष्ठी वर्तते, कृत्वा इति तु अव्ययं वर्तते, अतः समासो न भवति, अन्यथा ब्राह्मणकृत्वा इति अनिष्टं रूपं भवति स्म। एवं खलु। पूर्वोत्तरेति मूले द्रष्टव्यं। पूर्वोत्तरसाहचर्यात् कृतव्यमेव गृह्यते। नाम पूर्वोत्तरसाहचर्यात् नाम व्याख्याता कथयति सत्तव्याभ्यां कृद्भ्याम् इत्यर्थः। सूत्रे पूर्णगुणसुहितार्थः सत् इति अव्ययं वर्तते। क्षन्तव्यः, सत् इति कृतोः संज्ञा वर्तते, शत्रु इत्येतस्य शानचः च। सदव्येतव्य नाम सत् एतदनन्तरं किमस्ति सूत्रे अव्यय, तदनन्तरं किमस्ति तव्यपि कृतप्रत्यये एव वर्तते। अतः सहचरितयोः सहचरितस्यैव ग्रहणं। नाम उभयथापि साहचर्यं कृतप्रत्यययोः एव वर्तते। अतः प्रकृते अव्यय इति शब्दोऽपि कृतोः साहचर्यवशात् कृदन्तमेव अव्ययं ग्राह्यम् इति अत्र उच्यते। नाम एतादृशस्य व्याख्यानस्य मूले सा परिभाषा भवति या मया उक्ता। सहचरितयोः सहचरितस्यैव ग्रहणम्। अतः प्रकृते तत्र उभयपक्षादपि साहचर्यं वर्तते कृतप्रत्यययोः। अतः अव्ययमपि कृदन्तमेव अत्र ग्राह्यम् इति भावः। अतः तदेव व्याख्यातरा उक्तं सत्तव्याभ्यां कृतभ्याम् इत्यर्थः। अग्रे कथयति अनेकमन्यपदार्थेति सूत्रभाष्ये सर्वपश्चात् इति प्रयोगश्चेह लिङ्गं सर्वेषां पश्चात् अथवा सर्वस्य पश्चात् सर्वपश्चात्। यदि सर्वविधमपि अव्ययं गृहीतं स्यात् तर्हि सर्वस्य पश्चात् अथवा सर्वेषां पश्चात् इत्यत्र समासः न स्यात्। वा न वा? भाष्यकारः एवं समस्तप्रयोगं न कुर्यात्। कुतः? यतोहि षष्ठ्यन्तस्य अव्ययेन समासः एतेन सूत्रेण निषिद्धः अस्ति इति कृत्वा अतः भाष्यप्रयोगः अपि अत्र लिङ्गं भवति। किं यत् साहचर्यवशात् तत्र कृदन्तमेव अव्ययं षष्ठीसमासनिषेधाय प्रकृतसूत्रे ग्राह्यम् इति विशिष्टः कश्चन सिद्धान्तः अत्र भवति। समीचीनम्। अग्रे उच्यते तव्य इति सदव्ययतव्य इति सूत्रे उक्तं खलु, मूले कथयन्नस्ति खलु तव्य इति। परन्तु ततः पूर्वं मूले इतोपि कश्चन विषयः उक्तः खलु। तेन पश्यन्तु, तेन तदुपरि इत्यादिद्धमिति रक्षितः। तस्य उपरि तदुपरि रक्षितः नाम रक्षिताचार्यः कश्चन व्याकरणविद्वान् तन्मते इत्थं वर्तते इति भावः। सम्यक् इति अस्ति अत्र कश्चन विशेषः। अस्तु, इदानीम् अग्रिमं तव्य इति अस्ति खलु। तव्य इति उदाहरणं वक्ष्यते इत्यर्थः। मूले उक्तं खलु तव्य इति ब्राह्मणस्य कर्तव्यं कथयति अर्हे कृत्यतृचश्च तव्यत्तव्यानि अर्ह इति कृत्यस्तव्यः। आभ्यां सूत्राभ्यां विहितः तव्यप्रत्ययः कृत्यसंज्ञां भजते। कृत्यानां कर्तरिवा इति षष्ठी ब्राह्मणस्य कर्तव्यम् इत्यपि भवति, ब्राह्मणेन कर्तव्यम् इत्यपि भवति। ब्राह्मण तत्र कर्ता अस्ति, अतः कृत्यानां कर्तरिवा इत्यनेन षष्ठी भवति। सैषा षष्ठी अस्माभिः पूर्वं पठिता वर्तते, सुपठिता वर्तते। क्व
कारकप्रकरणे सम्यक् एवं खलु कथयति तव्यता तु भवत्येव नाम तव्यप्रत्ययेन एव अयं निषेधः उक्तः तव्यत् प्रत्ययेन सह तु अयं समासनिषेधः नास्ति यद्यपि तव्यत् इत्येतस्यापि तव्य इत्येव अवशिष्यते तथापि सूत्रे तव्य इति ग्रहणात् प्रकृते तव्यान्तेन एव समासनिषेधः तव्यदन्तेन सह तु समासनिषेधः न सम्यक् तदेव कथयति स्वकर्तव्यम् इत्युक्तम् एवं खलु कथयति व्याख्याता कथयति षष्ठीसमास इति शेषः कथयति तकारानुबन्धरहितस्यैव तव्यस्य सूत्रे ग्रहणात् तव्यतो न ग्रहणमिति भावः अयं विषयः मया उक्तः एव उदाहरणं पश्यामः स्वकर्तव्यं स्वस्य कर्तव्यमिति विग्रहः एवं खलु कृत्यानां कर्तृवा इति षष्ठी स्वेन कर्तव्यमित्यपि भवति तत्र तव्यतायोगात् समासनिषेधः नेति भावः ननु कथयति अग्रे ननु तव्यत् प्रत्ययमाश्रित्य ब्राह्मणकर्तव्यम् इति समाससम्भवात् किं तव्ययोगे तन्निषेधेन इत्यतः नाम ब्राह्मणकर्तव्यम् इत्यत्रापि तव्यतप्रत्ययं कुर्याम समासं कुर्मः कुतः समासनिषेधः तव्यप्रत्ययं पुरस्कृत्यैव उच्यमानः वर्तते व्यर्थं खलु इति चेत् न तथा उच्यते स्वरे भेदः एवं खलु स्वरे भेदो भवति भोः कथयति तव्यति कृते कृदुत्तरपदप्रकृतिस्वरेण प्रकृतिस्वरः अग्रे पठिष्यते तव्ये तु नेति फलभेद इति भावः एवं खलु नाम तत्र तव्येति सति प्रकृतिस्वरः भवति तव्ये सति तव्यप्रत्यये तु सः स्वरः न भवति इति फलभेदः सम्यक् अतः अस्य निषेधस्य प्रयोजनम् अस्त्येव तच्च स्वरव्यवस्थामितोपि सूक्ष्मतया विज्ञाय विषयस्फुरीभविष्यति सम्यक् अस्तु इदानीं अपरः विषयः इतोपि अवशिष्यते सूत्रे समानाधिकरणेन इत्युक्तं खलु समानाधिकरण व्याख्याता कथयति मूले उक्तं समानाधिकरणेन व्याख्याता कथयति समानाधिकरण इति कथयति समानाधिकरणेन षष्ठ्यं तन्न समस्यते इत्यत्रोदाहरणं वक्ष्यते इत्यर्थः तक्षकस्य सर्पस्य एवं खलु नाम समानाधिकरण्यं वर्तते तक्षकः कः सर्पः सर्पः कः तक्षकः अतः उभयत्रापि समानाधिकरण्यं वर्तते एवं खलु एकपदार्थवृत्तित्वं समानाधिकरणत्वम् अथवा समानाधिकरण्यमिति अग्रे पठिष्यते सामान्येन उभयत्रापि यदि प्रकृति उभयत्रापि यदि समाना एव विभक्तिः वर्तते पूर्वोत्तरपदयोः तर्हि तत्र समानाधिकरण्यम् अस्ति इति सामान्यतया कथयामः परन्तु एकपदार्थवृत्तित्वं समानाधिकरण्यमिति अग्रे पठिष्यते अचिरेण समासे एव अस्तु व्याख्याता किं कथयन् अस्ति पश्यामः कथयति अत्र समासे सति पुनः समासात् षष्ठ्युत्पत्तौ तक्षकसर्पस्येति न भवति एवं खलु अतः प्रकृते निषेधः उक्तः नाम सः अनिष्टः प्रयोगः एवं खलु अग्रे कथयति ननु षष्ठीसमासस्य निषेधे अपि विशेषणं विशेषेण बहुलम् इति कर्मधारय समासो दुर्वारः तक्षकस्य सर्पस्य तक्षकसर्पस्य षष्ठीसमासनिषेधस्तु उक्तः परन्तु पठिष्यते अचिरेण किं विशेषणं विशेषेण बहुलम्
तेन वा समासः अत्र स्यात्। अतः किं षष्ठीसमासनिषेधेन इत्यतः आह नाम षष्ठीसमासनिषेधेन किं प्रयोजनम्? अतः उच्यते किं विशेषणसमासस्त्विति मूले पश्यन्तु विशेषणसमासस्त्विह बहुलग्रहणान्न एवं खलु नाम विशेषणसमासस्तु भोः तत्र विशेषणं विशेषेण बहुलग्रहणसामर्थ्यान्न भवति क्वचित् प्रवृत्तिः क्वचित् अप्रवृत्तिः इति कारणात् एवं खलु इति कश्चन विशेषः। अग्रे उच्यते ननु षष्ठीसमासनिषेधसामर्थ्यादेव अत्र कर्मधारयो न भविष्यति। तत् किम् अगतिकगत्या बहुलग्रहणाश्रयणेन इति कश्चन विषयः अत्र उपस्थाप्यमानः वर्तते। अतः अवधानेन सर्वोऽपि विषयः पठनीयः। अग्रिमविषये अपि प्रवेशयिष्यति अस्मान्। मूले ये विषयाः केचन अग्रे सन्त्युच्यमानाः। सम्यक् पुनः पठामः। ननु षष्ठीसमासनिषेधसामर्थ्यादेव अत्र कर्मधारयो न भविष्यति। तत् किम् अगतिकगत्या बहुलग्रहणाश्रयणेन न च कर्मधारे स्वरः एव यथा स्यात् न तु षष्ठीसमासस्वरः इत्येतदर्थः षष्ठीसमासनिषेधः इति वाच्यम्। एवमपि न वक्तव्यं कुतः उभयथापि समासस्य इति अन्तोदात्तत्वस्य अविशिष्टत्वात् इति चेत् नैवम्। कर्मधारये हि सति गमनस्य श्रेयसः इत्यादौ श्रेयसः गमनस्य अथवा गमनस्य श्रेयसः उभयत्र षष्ठी अस्ति इत्यादौ षज्ज्यावमकन्पापवत्सु भावे इति पूर्वपदप्रकृतिस्वरः नाम एतेन सूत्रेण पूर्वपदप्रकृतिस्वरः भवेत्। षष्ठीसमासे तु अन्तोदात्तत्वं स्यात्। तन्मा भूत् इत्येतदर्थं षष्ठीसमासनिषेधः आवश्यकः इति समासनिषेधस्य चरितार्थत्वात् न तस्य विशेषणसमासनिवृत्तिसामर्थ्यम् इति बहुलग्रहणम् आश्रितं बहुलग्रहणस्य प्रयोजनमुक्तम्। अग्रे कथयति न चैवमपि तक्षकसर्प इति प्रथमान्तविग्रहे कर्मधारये सति तक्षकसर्पस्येति दुर्निवारम् इति वाच्यं कथयति निषेधसामर्थ्यादेव प्रथमान्तकर्मधारयमाश्रित्य तक्षकसर्पस्य इति एवं प्रयोगाभावोन्नयनात् नाम एतादृशाः प्रयोगाः एव न भवन्ति निषेधसामर्थ्यात् इति उच्यते। सम्यक् प्रयोगशरणं च व्याकरणम् अस्तु इति कश्चन विशेषः उक्तः। अग्रे कथयति अथ समानाधिकरणेन निषेधे उदाहरणान्तरमाह नाम अन्यत् उदाहरणं कथयन् अस्ति। किमाह गोर्धेनोरिति गोः धेनोः उभयत्र षष्ठी अस्ति इत्यादिषु षष्ठीसमासः प्राप्तः केन षष्ठी इत्यनेन सोऽप्यनेन वार्यते इत्यन्वयः। मूले उक्तं खलु गोर्धेनोः इत्यादिषु कथयति आदिना यूनः खरतेः यूनः इत्यादिसङ्ग्रहः तेऽपि शब्दाः अत्र ग्राह्याः। एवं खलु कथयति ननु षष्ठीसमासः एवत्र न प्रसज्येत पोटा युवतिस्थो कतिपय गृष्टिधेनुषा वेहत् इत्यादि सूत्रमग्रे पठिष्यते इति युवा खलति बलति वलति जरतीभिः इति च अन्यत् सूत्रं पठिष्यते अग्रे इत्यादि विशेषविहितकर्मधारयेण अत्र परस्यापि षष्ठीसमासस्य बाधितत्वात् एवं खलु इत्यत आह पोटा युवती इत्यादीनां विभक्त्यन्तरे चरितार्थानां परत्वात् बाधक इति मूले उक्तं खलु
पोटायुति इत्यादीनां विभक्त्यन्तरे चरितार्थानां परत्वात् बाधकः षष्ठीसमासः प्राप्तः एवं खलु। सोऽप्यनेन वार्यते, सः अपि येन अनेन नाम समानाधिकरणेन अत्र वार्यते इति भावः। एतत् सूत्रद्वयं च विस्तरेण अग्रे पठिष्यते। अत्र व्याख्याता कथयन्नस्ति। पोटायोति युवा खलति इत्यादिविधयः गौर्धेनुः युवा खलतिः इत्यादिषु प्रथमाविभक्त्यन्तेषु सावकाशाः। समीचीनम्। षष्ठीसमासस्तु राज्यः पुरुषः इत्यादौ असमानाधिकरणे सावकाशः। गोर्धेनोः यूनः खलतेः इत्यादिषु उभयं प्राप्तं। तत्र पोटायुवति युवा खलति फलति फलनिर्तिभिः इत्यादिविधीन् बाधित्वा षष्ठीसमासः प्राप्तः। सोऽप्यनेन समानाधिकरणेन निषेधेन वार्यते इत्यर्थः। एवं खलु। अग्रे कथयति न च निषेधसामर्थ्यादेव पोटायुतिस्तोक इत्यादि समासोऽपि बाध्यतामिति वाच्यं। तथापि न वक्तव्यं। कुतः? षष्ठीसमासे गोर्धेनोः इत्यादौ अन्यतरस्य पूर्वनिपातः, नाम कस्यचिदन्यस्य पूर्वनिपातः भविष्यति। पोटायुवती इत्यादि समासे तु गोयुवादिशब्दस्य एव इति फलभेदस्य स्पष्टत्वात् समानाधिकरणेन निषेधश्चायं क्वाचित् एव अन्यस्य पदार्थस्य इत्यर्थे अन्यपदार्थ इति निर्देशात्। एवं खलु। अन्यपदार्थे संज्ञायाम् इति किमपि तादृशः निर्देशः अत्र स्वीकृतः स्यात् इति चिन्तयामः। तेन नीलोत्पलस्य गन्धः इत्यादिसिद्धिः इति नाम क्वाचित्कत्वमपि अस्य समासस्य प्रतिपादितं वर्तते ग्रन्थकारेण। सम्यक् भवतु। तर्हि इतोपि पोटायुवति युवा खलति इत्यादि सूत्राणि पठित्वा पुनः सकृत् यदि अस्यां पङ्क्तौ दृष्टिः क्रियेत तर्हि विषयः यदि पूर्णतया अत्र न प्रविष्टः स्यात् बुद्धौ तर्हि पूर्णतया प्रवेष्टुं शक्यते। प्राक्परिचयः यदि द्वयोः सूत्रयोः वर्तते तर्हि तु क्लेशः एव नास्ति। क्लेशः यदि कश्चन अस्ति तर्हि तत् सूत्रद्वयं पठित्वा पुनः अत्र यदि विचारः क्रियते नूनमेव स्पष्टता पूर्णतया भवति। सम्यक्। अस्मिन् सूत्रे नाम अत्र इदं सूत्रं यदा आरब्धं पूर्णगुणसहितार्थ इत्यादिसूत्रस्थः विशेषः अत्र सम्पन्नो भवति। अग्रिमं सूत्रमधुना पठनीयं वर्तते। व्याख्याता तत्र इङ्गितं करोति। तेन च पूजायां मूलेपि व्याख्यात्रापि समग्रं सूत्रम् उक्तं वर्तते। तेन तृतीया विभक्तेः एकवचनान्तं भवति। च इति अव्ययपदं भवति। पूजायाम् इति च तत्र सप्तमी विभक्तेः एकवचनान्तं भवति। प्रकृते तदेव सुवामन्त्रितपराङ्वत्स्वर इत्यतः सुप् सः सुपा प्राकडारासमासः इत्यतः समासः तत्पुरुषः षष्ठी न निर्धारणे इत्यतश्च न इति अनुवर्तते। षष्ठीसमासस्य निषेधप्रपञ्चने एव वयं स्मः इत्यतः। व्याख्याता कथयति अत्र पूजाग्रहणं मतिबुद्धिपूजार्थेभ्यश्चेति सूत्रोपलक्षणं। तस्य सूत्रस्य अवगमनम् अथवा तत्सूत्रस्य कृते अत्र पूजाग्रहणं कृतं वर्तते। तदाह मतिबुद्धीति सूत्रेण एवं खलु। तत्र मूले उक्तं खलु मतिबुद्धि इति सूत्रेण विहितः यः क्तः तदन्तेन षष्ठी न समस्यते इति सूत्रस्य अर्थः। सम्यक्। अस्य उदाहरणानि अपि च कः सिद्धान्तः अत्र उक्तः वर्तते तद् वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंहार्यते। मङ्गलं कुर्मः।
मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते एवञ्च तत्पुरुषसमासप्रकरणस्यास्य अस्माकं क्रमे पञ्चमः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।